नमस्कार मित्राणि, शुभसन्ध्या। भारतीय ज्ञान परंपरायां दर्शनशास्त्रस्य स्थानं स्वतन्त्र भवति एव। अतः इदानीम् अपि दर्शनशास्त्रस्य महत्त्वं समाजे उपलभ्यते। दर्शनशास्त्राणि यथा पूर्वस्मिन् समये आसीत् तस्य महत्त्वं तथैव इदानीम् अपि समाजे तस्य महत्त्वं वर्तते एव। वयं दर्शनशास्त्राणां चर्चा सम्पर्के अग्रिमं सोपानं प्रति गच्छामः, यत्र वयं वैशेषिकदर्शनविषये आलोचनां कुर्मः एव। पूर्वं वयं सांख्य दर्शनं, योग दर्शनं, पुनश्च न्याय दर्शन संपर्के आलोचनां कृतवन्तः। तस्य तेषां दर्शनानां प्रवर्तकाः के वर्तन्ते, तेषां जीवनी विषये चर्चां कृतवन्तः। पुनश्च शिक्षाशास्त्री परीक्षानुगुणं केचन प्रश्नानाम् अपि वयम् अभ्यासं कृतवन्तः एव। यदि तत्सर्वं सत्रं भवन्तः न दृष्टवन्तः, उपरि ऐ बटन् मध्ये तस्य लिङ्क् वर्तते, तत्र गत्वा भवन्तः द्रष्टुम् अर्हन्ति एव। सम्प्रति प्रारम्भं कुर्मः, जानीमः वैशेषिकदर्शनम् इत्युक्ते किं, पुनश्च एतस्य प्रवर्तकस्य संक्षिप्त परिचय, इतोपि परीक्षोपयोगी केचन प्रश्नानां सम्पर्के एव। यदि भवन्तः शिक्षाशास्त्रनिमित्तं सिद्धतां कुर्वन्ति तर्हि भवतां कृते अत्यन्तं महत्त्वपूर्णं भवति एव सत्रमिदं। दर्शनं यदि पश्यामः, सामान्यरूपेण वदामि केवलं, दर्शनं तु दर्शनस्य भागद्वयं भवति। एकं भवति आस्तिकदर्शनम्, अन्यम् एकं भवति नास्तिकदर्शनं। नास्तिकं नाम वेदनिन्दकाः, वेदनिन्दकाः नास्तिकाः। पुनश्च आस्तिकाः वेदेषु विश्वासं कुर्वन्ति, नास्तिकाः वेदेषु न विश्वसन्ति। आस्तिकदर्शन षड्सु भागेषु विभक्ताः सन्ति। एकं भवति सांख्य, द्वितीयम् अस्ति योगः, तृतीयं भवति न्यायः, वैशेषिक, पुनश्च मीमांसा, वेदान्तदर्शनम्। एवं प्रकारेण षड्सु भागेषु एव आस्तिकदर्शनं विभक्तः भवति। किन्तु नास्तिकदर्शनं त्रिषु भागेषु विभक्तः। एकम् अस्ति चार्वाक, जैन, बौद्ध। केचन दार्शनिकानां, केचन पंडितानां मतं भवति नास्तिकदर्शनम् अपि षड्सु भागेषु विभक्तः, यत्र ते बौद्धदर्शनस्य विभागीकरणं कुर्वन्ति एव। भिन्नविषयः अस्ति, तस्मिन् विषये अनन्तरं चर्चां कुर्मः। सामान्यरूपेण यदि कुत्रचित् प्रश्नम् आगच्छति, दर्शनं कतिविधं, दर्शनं द्विविधं भवति। एकम् अस्ति आस्तिकम्, अन्यम् एकम् अस्ति नास्तिकम्। आस्तिकदर्शनं कतिषु भागेषु विभक्तः इत्युक्ते षड्सु भागेषु विभक्तः एव। ते च वर्तन्ते सांख्यदर्शनं, योगदर्शनं, न्यायदर्शनं, वैशेषिकदर्शनं, मीमांसादर्शनं, वेदान्तदर्शनं। तथैव नास्तिकमपि त्रिषु भागेषु विभक्तः, चार्वाक, जैन, बौद्ध। एवं प्रकारेण दर्शनस्य विभागीकरणं भवति एव। पूर्वमेव अस्माकं चर्चा जाता एव सांख्यविषये, योगविषये, पुनश्च न्यायविषये। अद्य वयं वैशेषिकविषये एव चर्चां कुर्मः एव। वैशेषिकदर्शनस्य प्रणेता भवति महर्षि कणादः एव। अनेकानां मतम् अपि भवति, बहूनां मतं भवति, अनेके न वक्तव्यम् एव, बहूनां मतं भवति। कणादः एव भौतिकविज्ञानस्य प्रणेता, पुनश्च परमाणु इत्यस्य अपि जनकः। जनाः पाश्चात्यजनान् इति वदन्ति यत् परमाणु इत्यस्य जनकः इति, किन्तु प्रत्यक्षपक्षे यदि वयं पश्यामः, महर्षि कणादः एव परमाणु इत्यस्य एव जनकः भवति एव। तस्य जीवनविषये अपि वयं सामान्यरूपेण अग्रे चर्चां कुर्मः। इदानीं केवलं पश्यन्तु, एतद् महर्षि कणादस्य एव चित्रं वर्तते। पश्यन्तु, वैशेषिकदर्शनम् इत्युक्ते किम् अस्ति, पुनश्च कणादस्य सामान्यं जीवनमपि। दर्शनम् इदं सामान्यतया सर्वेभ्यः दर्शनेभ्यः विशेषतम् आवहति, तस्मात् इदं वैशेषिकं दर्शनम् इति प्रसिद्धं भवति। यदि पश्यामः चेत् सांख्यदर्शनं पश्यन्तु, योगदर्शनं पश्यन्तु, न्यायदर्शनं पश्यन्तु, मीमांसां पश्यन्तु, वेदान्तदर्शनं पश्यन्तु। एतेषु दर्शनेषु यथा अस्ति तथा अत्र नास्ति। अत्र सामान्यरूपेण परिवर्तनम् अस्ति एव। अत्र कणादस्य आत्मजीवनम् एव, स्वजीवनेषु यत्किमपि अनुभूतवान् तत् आधारीकृत्य एव अत्र एतस्य दर्शनस्य निर्माणं कुर्वन्ति। अतः एतस्य दर्शनस्य नाम भवति वैशेषिकदर्शनम् इति। किञ्चित् अन्यदर्शनेषु विशेषतां स्वीकरोति, अतः एतस्य दर्शनस्य नाम वैशेषिकदर्शनम् इति भवति एव। अवगतवन्तः एव। वैशेषिक इति शब्दस्य अर्थं किम् अस्ति, अन्यदर्शनानाम् अपेक्षया अत्र सामान्यरूपेण परिवर्तनम् अस्ति एव, किञ्चित् विशेषताम् अत्र भवति, अतः एतस्य नाम भवति वैशेषिकदर्शनम् इति एव। परवर्ति बिन्दुं पश्यन्तु। विशिष्यते सर्वत्र व्यवच्छिद्यते येन सह विशेषः, विशेषाभ्यां साधम्य वैधम्याभ्यां प्रभवति व्यहरति च वैषयिकम्। इत्युक्ते अन्यदर्शन अपेक्षया विशिष्यते, विशेषताम् अत्र अस्ति। अन्यदर्शन अपेक्षया अत्र सामान्य विशेषताम् अस्ति। सः विशेषाभ्यां गुणद्वयम् अत्र भवति। एकमस्ति साधम्य, अन्यमेकमस्ति वैधम्य। एतयोः कारणात् एतस्य नाम भवति वैशेषिकम् इति।
अस्तु परवर्ती अस्ति एतस्य दर्शनस्य अन्यमेकमपि नामं भवति औलिक्यम्। औलिक्यदर्शनम् इति जनानाम् अपि मतं भवति। एतस्य दर्शनस्य अपरं नाम अस्ति औलिक्यदर्शनं। कथनस्य कारणं किम् अस्ति अग्रे तद् वदामि एव। एतस्य प्रवर्तकः कः वर्तते महर्षि कणादः एव। अनेक जनाः एतस्य नाम कणाद ऋषिमपि कणभुक् इत्यपि वदन्ति। तस्य जन्मविषये पश्यामः चेत् ईसापूर्व इत्युक्ते ख्रीष्टपूर्व द्वितीय एव तस्य जन्मस्थानं भवति एव। भौतिकविज्ञानस्य अपि प्रवर्तकः वर्तते एव। पश्यन्तु कणभुक् इति नामस्य कः अभिप्रायः अस्ति एकवारम् एतद् ज्ञातव्यमेव। अनेकजनानां मतं भवति कणाद इति तस्य नाम इति किमर्थमस्ति इत्युक्ते सः उच्छिष्ट भोजनतः कणं स्वीकृत्य भोजनं कुर्वन् आसीत्। एकं कणम् इत्युक्ते लघु कणम् एतद् भवति एकं कणं, यथा बिन्दुः अत्र भवन्तः द्रष्टुम् अर्हन्ति। एकं कणं भवति, प्रत्येकं कणस्य सः रक्षां कुर्वन् आसीत्। प्रत्येककणं भुक्त्वा एव सः स्वजीवनं चालितवान्, अतः तस्य नाम कणादः इति अभवत् इति जनानां मतं भवति। जनश्रुतिः अस्ति एव। कणभुक् इति कथनस्य अभिप्रायः कणं केवलं सः भुक्तवान् एव, अतः तस्य नाम कणाद इति अभवत् एव। अनन्तरम् इतोपि एकं विषयम् उक्तवान् एव, औलिक्यदर्शनं वैशेषिकत्वम् अस्ति एव, पुनश्च औलिक्यदर्शनम् इति किमर्थम् अस्ति? औलिक्यदर्शन इति कथनस्य अभिप्रायः अत्र भवति उल्लुकम् एवं किमस्ति एव नाम कणाद ऋषिः कणं केवलं स्वीकृतवान् एव। यथा उल्लुकः रात्रिकाले अपि प्रत्येकं कीटं कणं दृष्ट्वा तस्य भक्षणं करोति, तथैव कणाद ऋषिः अपि प्रत्येककणं सः द्रष्टुं नाम समर्थः आसीत्। अतः भगवान् स्वयम् एव तत्र प्रीति भूत्वा एव कणाद ऋषि निकटे प्रीति भूत्वा एव तस्मै ज्ञानं दत्तवान् एव। अतः तदनन्तरं यथा उल्लुकः एव कार्यं करोति तथैव कणाद ऋषेः कार्यमासीत्। अतः जनानां मतं भवति यत् औलिक्यदर्शनम् इति विशेषताम् अस्ति। अतः वैशेषिकदर्शनं भवति। पुनश्च रात्रिकाले उल्लुकवत् एतद् ज्ञानं ते प्राप्तवन्तः। अतः उल्लुकवत् इति नास्ति, उल्लुकरूपेण अपि ज्ञानं, उल्लुकरूपेण स्वयं भगवान् तस्य कृते ज्ञानं दत्तवान्, अतः औलिक्यदर्शनम् इति अपि जनाः वदन्ति एव। एतत् सामान्यं विषयः आसीत् एव। यथा अन्यदर्शनतः किञ्चित् अत्र विशेषता अस्ति, अतः एतस्य नाम वैशेषिकदर्शनं। पुनश्च एतस्य प्रवर्तकः भवति महर्षि कणादः एव। भौतिकविज्ञानस्य अपि प्रवर्तकः भवति, परमाणु इत्यस्य अपि जनकः वर्तते। पुनश्च एतस्य दर्शनस्य अन्य एकं नामं भवति, तद् उच्यते औलिक्यदर्शनम् इति। औलिककाणदिनी इति भवति, किन्तु औलिक्यदर्शनम् इत्यस्य अन्यम् एकं नाम भवति एव। कणाद ऋषेः अन्य एकं नाम भवति कणभुक् इति। तस्य जन्म इत्यादि विषये चर्चयामः चेत् ख्रीष्टपूर्व द्वितीय शताब्दी इति जनानां मतं भवति एव। एतत् सामान्यरूपेण तस्य दर्शनस्य परिचयः पुनश्च कणाद ऋषेः परिचयविषये ज्ञातवन्तः एव। परवर्ती अग्रे पश्यामः। कणाद ऋषिविषये वायुपुराणतः भवन्तः ज्ञातुं पारयन्ति एव। पुनश्च न्यायदर्शनेन सह एतस्य किञ्चित् सम्पर्कः अपि अस्ति एव। वैशेषिकदर्शनस्य किञ्चित् सामान्यरूपेण न्यायदर्शनस्य सम्पर्कः भवति एव। अग्रे पश्यामः। संसारस्य प्रत्येकवस्तु स्वस्व विशेषतां भिन्नतां वा प्रतिपादयति इत्यस्य दर्शनस्य मूलं ध्रुवं च सत्यम्। एतस्य दर्शनस्य मूलम् अंशं यदि पश्यामः चेत् सत्यम् इदं भवति यत् संसारस्य प्रत्येकं तत्त्वं, संसारस्य प्रत्येकवस्तु स्वस्व विशेषतां धारयति। अतः प्रत्येकवस्तु भिन्नता अस्ति। यथा हस्तस्य कार्यं यद् भवति तद् कार्यं पादस्य न भवति। पादस्य विशेषता पादे भवति, हस्तस्य विशेषता हस्ते भवति। हस्तयोः मध्ये अपि विशेषता भवति। यथा वामहस्त कार्यं करोति तथा दक्षिणहस्त कार्यं कर्तुं न पारयति। वामहस्ते यत् कार्यं भवति तत् कार्यं दक्षिणहस्त कदापि कर्तुं न पारयति। अतः सर्वेषां किञ्चित् भिन्नता भवति एव। इत्यस्य दर्शनस्य किं भवति? मूलं ध्रुवं सत्यं किम् अस्ति? प्रत्येकवस्तुः भिन्नता अत्र दर्शयति एव। परवर्ती समये पश्यन्तु। दर्शने अस्मिन् षड् पदार्थाः गण्यते। अस्मिन् दर्शने कति पदार्थाः सन्ति इत्युक्ते षड् पदार्थाः सन्ति। द्रव्य, गुणः, कर्म, सामान्य, विशेषः, समवायः। कति गुणाः सन्ति? द्रव्यं षड् गुणाः सन्ति, ते षड् पदार्थाः, क्षम्यतां षड् पदार्थाः सन्ति। ते च वर्तन्ते द्रव्यं, गुणः, कर्म, सामान्य, विशेषः, समवायः। एवं प्रकारेण षड् पदार्थाः सन्ति एव। परवर्ती समये पश्यन्तु। क्रियागुणवत् समवायिककारणं द्रव्यम् इति द्रव्यलक्षणं। द्रव्यस्य लक्षणं विषये अत्र किं भवति? क्रियागुणवत् समवायिककारणं। क्रियागुणानुसारम् एतस्य सम्पर्कः भवति, अतः एतद् भवति द्रव्यस्य लक्षणं। पृथिव्या
पृथ्वी आपते अत्र द्रव्याणां सम्पर्के यदि चर्चां कुर्मः चेत् अत्र नवद्रव्याणि सन्ति। पृथिवी, जीव, आकाश, काल, दिग, आत्मा, मन, एते नव पदार्थाः अत्र द्रव्याणि अत्र सन्ति एव। द्रव्यस्य उपरि आश्रितः कश्चित् पदार्थः गुणः। द्रव्यस्य उपरि यदि कश्चन स्वस्य अधिकारं स्थापयति तदेव किम् उच्यते, गुणः इति उच्यते एव। सामान्यरूपेण एतस्य किञ्चित् विवरणं करोमि। अत्र दर्शनस्य मुख्यं वस्तु भवति एव, संसारे प्रत्येकवस्तु स्वस्व गुणं स्वीकरोति। दर्शने पश्यामः चेत् कति पदार्थाः सन्ति, 6 पदार्थाः सन्ति। ते च वर्तन्ते द्रव्य, गुणः, कर्म, सामान्य, विशेष, समवायः। पुनश्च अत्र कति द्रव्याणि सन्ति इत्युक्ते 9 द्रव्याणि सन्ति एव। द्रव्यस्य उपरि हि गुणस्य आश्रयः भवति इति अत्र मतमपि भवति एव। अग्रे पश्यामः। अग्रे अस्ति 24 गुणाः सन्ति। द्रव्य इत्युक्ते किं ज्ञातवन्तः, अत्र भवन्तः पश्यन्तु। अत्र किं लिखितमस्ति, क्रियागुणवत् समवायिकारणं द्रव्यमिति द्रव्यलक्षणम्। इत्युक्ते द्रव्याणां विषये ज्ञातवन्तः 9 द्रव्याणि सन्ति। इदानीं गुणानां विषये जानीमः एव। द्रव्यम् इत्युक्ते किं ज्ञातवन्तः, कति द्रव्याः सन्ति इत्युक्ते 9 द्रव्याः सन्ति। द्रव्यात् परं गुणानां विषये जानीमः। गुणपरं कर्म, सामान्य, विशेष, समवाय विषये चर्चां कुर्मः एव। यतोहि दर्शने कति पदार्थाः सन्ति, 6 पदार्थाः सन्ति। 6 पदार्थेषु द्रव्यविषये ज्ञातवन्तः एव। गुणविषये इदानीं पश्यामः एव। कति गुणाः सन्ति, 24 गुणाः सन्ति। के च ते, प्रश्नः भवितुम् अर्हति, वैशेषिकदर्शने कति गुणाः सन्ति इत्युक्ते 24 गुणाः सन्ति। रूप, 24 गुणानां विषये वदामि। रूप, रस, गन्ध, स्पर्श, संख्या, परिमाण, पृथक्त्वं, संयोगः, विभागः, परत्वम्, अपरत्वं, गुरुत्वं, द्रव्यत्वं, स्नेहः, शब्द, बुद्धि, सुख, दुःख, इच्छा, द्वेषः, प्रयत्नः, धर्म, अधर्मः, संस्कारः, एवं प्रकारेण 24 गुणाः सन्ति। एकवारं पुनश्च वदामि, किञ्चित् भवन्तः लिखन्तु। सम्भाव्यकाले अपि एतस्य स्क्रीन्शाट् अपि स्वीकुर्वन्तु। एतस्य PDF अपि भवन्तः प्राप्स्यन्ति, किञ्चित् कालः तदर्थम् आवश्यकं भवति एव। 24 गुणाः सन्ति। रूप, रस, गन्ध, स्पर्श, संख्या, परिमाण, पृथक्त्वं, संयोगः, विभागः, परत्वम्, अपरत्वं, गुरुत्वं, द्रव्यत्वं, स्नेहः, शब्द, बुद्धि, सुख, दुःख, इच्छा, द्वेष, प्रयत्नः, धर्म, अधर्मः, संस्कारः, एवं प्रकारेण 24 गुणाः भवन्ति एव। गुणानां विषये ज्ञातवन्तः। अग्रे किम् अस्ति पश्यन्तु। किं दृष्टवन्तः, प्रारम्भिकसमये 6 पदार्थाः सन्ति। 6 पदार्थेषु 9 द्रव्याणि सन्ति। 24 कर्माणि सन्ति। 24 कर्मणि सन्ति, गुणाः सन्ति, क्षम्यतां, 24 गुणाः सन्ति। तदनन्तरं किम् अस्ति, कर्मः। कर्मविषये इदानीं पश्यन्तु। एकद्रव्यं गुणं संयोगविशेषेषु अपेक्षकारणम् इति कर्मलक्षणम्। इत्युक्ते एकद्रव्यं गुणं संयोगविभागेषु कारणम् इति कर्मलक्षणम्। प्रत्येकस्य द्रव्यस्य गुणं भिन्नं भिन्नम् अस्ति। एतदेव किं भवति, कर्मलक्षणं भवति एव। उत्क्षेपणं परवर्ती समये अस्ति। कर्मणः अपि 5 भागेषु विभक्ताः भवन्ति। उत्क्षेपणम्, अक्षेपणम्, अपक्षेपणम्, आकुञ्चनं, प्रसारणं, गमनम्। एवं प्रकारेण कर्मणः किं भवन्ति, क्षम्यताम्, एवं प्रकारेण कर्मणः 5 भागेषु विभक्ताः भवन्ति। उत्क्षेपणम्, अपक्षेपणम्, आकुञ्चनं, प्रसारणं, गमनम्। एवं प्रकारेण कर्मणः 5 भेदाः सन्ति। 5 भागेषु एते विभक्ताः सन्ति एव। परवर्ती समये पश्यन्तु। नित्यम् एकम्। इदानीं पर्यन्तं द्रव्यविषये ज्ञातवन्तः, कर्मविषये ज्ञातवन्तः, गुणानां विषये ज्ञातवन्तः। नाम 9 कर्माणि, 6 पदार्थाः सन्ति। 6 पदार्थेषु 9 द्रव्याणि सन्ति। तदुपरान्त एव 24 गुणाः सन्ति, 5 कर्मणः सन्ति। इदानीम् अग्रे किम् अस्ति, लक्षणं। चतुर्थे अस्ति लक्षणं। नित्यम् एक अनेक समवेय, नित्यम् एकम् अनेक समवेतं च सामान्यम् इति सामान्य लक्षणं। सामान्य रूपेण लक्षणं किम् अस्ति, नित्यम् एकम् अनेकं समवेतम्। एवं प्रकारेण किं भवति, लक्षणमपि सामान्य रूपेण भवन्ति एव। किन्तु परम् इत्युक्ते किन्तु
सामान्यम् अपरं सामान्यं च इति सामान्यं द्वौ भेद सामान्यमपि किं भवति प्रकारद्वयं भवति एकं भवति सामान्यम् अन्यम् एकं भवति सामान्यस्य अपि भेद नाम प्रकारद्वयं भवति एव परवर्ती समये अस्ति लक्षणं नित्यद्रव्य वृत्तयोः व्यवार्थकः विशेषः इति विशेषस्य लक्षणं भवति विशेषस्य यदि संख्या विषये पश्यामः चेत् अनन्ता भवति इदानीं पर्यन्तं भवन्तः दृष्टवन्तः द्रव्याणां संख्या ज्ञातवन्तः द्रव्याणां संख्या अस्ति 9 गुणानां संख्या अस्ति 24 कर्मणां संख्या अस्ति 5 सामान्यस्य अपि 4 विभागाः सन्ति अनन्तरं किम् अस्ति विशेषः विशेषः किं भवति अनन्तः सन्ति एतस्य गणनां कर्तुं वयं न पारयामः प्रशस्तपादं पादेन उक्तं योगिभिः विशेषस्य दर्शनं क्रियते प्रशस्तपादेन उक्तं प्रसक्तपादेन उक्तं योगिभिः विशेषस्य दर्शनं क्रियते नित्यसम्बन्ध अयूत सिद्धांत संबंधः वा समवायः समवाय अन्तिमे आसीत् समवाय अपि किमस्ति समवायस्य विभागद्वयं भवति एकमस्ति नित्यसम्बन्ध अन्यम् एकं भवति अयूत सिद्धांत संबंध एवं प्रकारेण समवाय अपि द्विविधं भवति अयं भवति नित्यः नित्य इत्युक्ते सत्यं भवति अस्मिन् दर्शने द्वे प्रमाणे दर्शने किमस्ति प्रमाणद्वयम् अस्ति एकं भवति प्रत्यक्षम् अन्यम् एकं भवति अनुमानं यथा वयं न्यायदर्शने दृष्टवन्तः 4 सन्ति साङ्ख्ये अपि तथैव सन्ति प्रत्यक्षम् अनुमानम् अत्र किमासीत् प्रत्यक्षम् अनुमानं प्रमाणं शाब्द इति न्यायदर्शने आसीत् प्रमाणचतुष्टयम् अत्र केवलं प्रमाणद्वयम् अस्ति एकमस्ति प्रत्यक्षम् अन्यम् एकमस्ति अनुमानं प्रत्यक्षम् इत्युक्ते चक्षुः पुरतः यद् भवति तद् भवति प्रत्यक्षम् अनुमानं यत् कुर्मः तदेव उच्यते अनुमानम् इति अतः अत्र प्रमाणद्वयं भवति एते उपमानशब्दप्रमाणे अनुमाने एव भवन्तः अतः सामान्यरूपेण अस्ति उपमानशब्दप्रमाणे अनुमान एव भवन्तः ज्ञातवन्तः एव पुनश्च एकवारं वदामि द्रव्याणां संख्या विषये किञ्चित् ज्ञातव्यं कति पदार्थाः सन्ति 6 पदार्थाः सन्ति 9 द्रव्याणि सन्ति 24 गुणाः सन्ति 5 कर्मणः सन्ति सामान्यद्वयं विशेषः अनन्तः सन्ति समवायः द्वयं वर्तते एवं प्रकारेण एतस्य किञ्चित् सारांशं भवन्तः स्थापयन्तु मनसि एव सम्प्रति प्रश्नोत्तराणाम् अभ्यासं कुर्मः एव वैशेषिकदर्शनस्य अपरं नाम किम् अस्ति यद् वैशेषिकदर्शनमस्ति तस्य अन्य नाम किम् अस्ति औलिक्यदर्शनं धर्मदर्शनं विशेषदर्शनं ज्ञानदर्शनं समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव एतस्य दर्शनस्य समीचीनम् उत्तरं किं भवति पश्यामः चेत् एतस्य समीचीनक्रमः भवति औलिक्यदर्शनम् इति वैशेषिकदर्शनस्य अपरनाम भवति औलिक्यदर्शनं कथनस्य अभिप्राय उल्लुकरूपेण एव दर्शनविषये एव ज्ञानं प्रदानम् अकरोत् एव भगवान् एव कणादाय अतः एतस्य दर्शनस्य नाम औलिक्यदर्शनम् इति अपि जनाः वदन्ति एव वैशेषिकदर्शनस्य अपरनाम किमस्ति औलिक्यदर्शनम् इति परवर्ती प्रश्नं प्रति गच्छामः प्रथमः प्रश्नः अस्ति भवन्तः अपि उत्तराणि अपि अत्र कामेण्ट् बाक्स् मध्ये लिखन्तु वैशेषिकदर्शनस्य प्रवर्तक आचार्यः कः वैशेषिकदर्शनस्य कः प्रवर्तक आचार्यः भवति महर्षि कपिलः महर्षि जैमिनी महर्षि कणादः महर्षि गौतमः सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव वैशेषिकदर्शनस्य प्रवर्तक आचार्यः कः अस्ति महर्षि कपिलः भवति साङ्ख्यदर्शनस्य प्रणेता अतः अयं न भवितुम् अर्हति एव तदनु अस्ति जैमिनी भवति मीमांसादर्शन अतः अयमपि विकल्पः अशुद्धं भवति कणादं पश्यन्तु कणाद किम् अस्ति एव वैशेषिकदर्शनस्य एव प्रणेता भवति अतः अयं विकल्पं शुद्धं भवति परवर्ती समये अस्ति महर्षि गौतम महर्षि भवति किं अक्षपाद गौतम इति भवति तस्य अन्य एक नाम गौतम ऋषि भवति न्यायदर्शनस्य प्रवर्तक आचार्यः अतः अयं विकल्पः अपि न भवति एव अतः सम्यक् उत्तरम् अत्र भवति महर्षि कणादः एव कणाद इत्यपि तत्रापि नाम्नापि कश्चन कणभुक् अपि केचन जनाः वदन्ति सम्यक् उत्तरम् अत्र अस्ति महर्षि कणादः इति वैशेषिकदर्शनस्य प्रवर्तक आचार्यः कः कणादः परवर्ती प्रश्नं प्रति गच्छामः विशेषपदार्थाः कुत्र निवसन्ति विशेषपदार्थाः कुत्र निवसन्ति समवाये नित्यद्रव्ये अनित्यद्रव्ये अभावे विशेषद्रव्याः कुत्र सन्ति इति अत्र प्रश्नं करोति प्रारम्भिकसमये अवगच्छन्तु एव कति पदार्थाः सन्ति इत्युक्ते 6 पदार्थाः सन्ति के च ते 6 पदार्थाः द्रव्यं गुणः कर्मः पुनश्च अस्ति समवायः विशेषः पुनश्च सामान्यम् एवं प्रकारेण कति पदार्थाः सन्ति 6 पदार्थाः सन्ति तत्रापि द्रव्याणां संख्या पश्यामः चेत् भवति 9
पुनश्च कर्म तदनु अस्ति किं द्रव्यपरमस्ति गुणाः भवन्ति 24, कर्मणा भवन्ति 5, पुनश्च सामान्यं 2, विशेषः भवन्ति अनन्ताः, समवायः 2। एवं प्रकारेण सन्ति। अत्र प्रश्नं करोति विशेषपदार्थाः कुत्र निवसन्ति, ये विशेषपदार्थाः सन्ति ते कुत्र निवसन्ति। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव नित्यद्रव्ये कुत्र भवन्ति, नित्यद्रव्ये एव विशेषः भवन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। वैशेषिकमतानुसारेण प्रमाणानां संख्या कति, वैशेषिकमतानुसारं कति प्रमाणानि सन्ति, 2, 4, 5, 6। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। मतानुसारेण प्रमाणानां संख्या कति भवति। पश्यामः चेत् अत्र सम्यक् उत्तरं भवति 2 इति। यतोहि अत्र नाम मतद्वयम् अस्ति, एकम् अस्ति प्रत्यक्षम्, अन्यम् एकम् अस्ति अनुमानम्। अतः सम्यक् विकल्पः भवति एव प्रमाणद्वयम् इति। न्यायदर्शने 4, साङ्ख्यदर्शने 3, योगदर्शने कति प्रमाणानि सन्ति भवन्तः तत्र चार्ट् बाक्स् मध्ये निश्चयेन लिखन्तु एव। परवर्ती प्रश्नं प्रति गच्छामः। पञ्चमः प्रश्नः अस्ति वैशेषिकदर्शने कति पदार्थाः प्रतिपादिताः। प्रश्नः अस्ति एव वैशेषिकदर्शने कति पदार्थाः प्रतिपादिताः। वैशेषिकदर्शने कति पदार्थाः सन्ति इत्युक्ते 6 पदार्थाः सन्ति। केचते द्रव्यं गुणः, नाम एकवारं पुनश्च वदामि, द्रव्यं पुनश्च गुणं, तदनु एव कर्म, पुनश्च अस्ति विशेषः, सामान्यं, समवायः। एवं प्रकारेण 6 पदार्थाः सन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। षष्ठः प्रश्नः अस्ति वैशेषिकदर्शने कर्मणि कियन्ति सन्ति। वैशेषिकदर्शने कर्माणां संख्या कियती भवति, 4, 5, 6, 7। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। वैशेषिकदर्शने कर्माणां संख्या भवति एव 6। क्षम्यतां 5 कर्मणः सन्ति। कति कर्मणः सन्ति इत्युक्ते 5 कर्मणः सन्ति। केचते एकवारं पश्यन्तु, उत्क्षेपणम्, अपक्षेपणम्, आकुञ्चनं, प्रसारणं, गमनम्। एवं प्रकारेण 5 कर्मणः सन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। कति कर्माणि सन्ति इत्युक्ते 5 कर्माणि सन्ति एव। पदार्थाः कति विधाः भवन्ति। ये वैशेषिकदर्शने कति विधाः पदार्थाः सन्ति, 1, 2, 3, 4। पदार्थानां तु संख्या मया तु उक्तमेव पूर्वमेव, 6 पदार्थाः सन्ति, किन्तु पदार्थाः कति विधाः भवन्ति, 1, 2, 3, 4। पश्यामः चेत् अत्र समुचितविकल्पः भवति वैशेषिकदर्शने पदार्थाः 2 विधाः भवन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। अष्टमः प्रश्नः अस्ति चतुर्विध अभावे अयं न स्वीक्रियते। चतुर्विध अभावे अयं न स्वीक्रियते। प्राग्भावः, प्रध्वंसभावः, न्यूनाभावः, अत्यन्तभावः। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव चतुर्विधे अभावे अयं न स्वीक्रियते, अत्यन्तभावः एव अत्र न स्वीक्रियते एव। समीचीनविकल्पः भवति एव। क्षम्यतां, चतुर्विध अभावे तु अत्यन्तभावः अस्ति एव, नास्ति चेत् न्यूनाभावः नास्ति एव। अतः समुचितविकल्पः भवति चतुर्थविकल्पः न्यूनाभावः इति। परवर्ती प्रश्नं प्रति गच्छामः। द्रव्याणि कति भवन्ति। वैशेषिकदर्शने कति द्रव्याणि सन्ति, 8, 10, 9, 18। समीचीनविकल्पं यदि पश्यामः चेत् अत्र समीचीनविकल्पः भवति वैशेषिकदर्शने 9 द्रव्याणि सन्ति। कति द्रव्याणि सन्ति इत्युक्ते 9 द्रव्याणि तत्र भवन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। भावपदार्थाः द्रव्य, गुण, कर्म, समवाय, सामान्यं च भवन्ति। भावपदार्थाः द्रव्य, गुण, कर्म, समवाय, सामान्यं च भवन्ति। विशेषे अभावः, अनुमानम्, अवयवः। समीचीनम् उत्तरं किं भवति भवन्तः वक्तुम् अर्हन्ति एव। भावपदार्थाः द्रव्य, गुण, कर्म, समवाय, सामान्यं च भवन्ति। विशेषे एव भवति एव, यतो हि विशेषः अनन्तः भवति। परवर्ती प्रश्नः अस्ति मन्वधर्म उक्तावलेः प्रणेता कः। विज्ञानेश्वरः, कुल्लुकः, मेघातिथिः, मनुः। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव कुल्लुकः इति। समुचितविकल्पः भवति कुल्लुकः इति। परवर्ती प्रश्नं प्रति गच्छामः। 12 प्रश्नः अस्ति एव जातिमत्वम् इति कस्य लक्षणं। सामान्यं, गुणस्य, द्रव्य, समवायस्य, द्रव्यस्य। जातिमत्वम् इति कस्य लक्षणं भवति, सामान्यस्य, गुणस्य, समवायस्य, द्रव्यस्य। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव द्रव्यस्य इति। जातिमत्वम् इति कस्य लक्षणं भवति, द्रव्यस्य एव लक्षणं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। 13 प्रश्नः अस्ति मृतद्रव्याणि कति भवन्ति। मृतद्रव्याणि कति भवन्ति, 4, 6, 9, 5। सामान्यरूपेण पश्यामः चेत् केवलम् अत्र पृच्छति द्रव्याणां संख्या का अस्ति। सम्यक् विकल्पः अत्र भवति
द्रव्याणां संख्या यदि पश्यामः चेत् पदार्थाः षड् सन्ति, द्रव्याणां संख्या भवति नव, किन्तु नवतः मूर्तद्रव्याणि कति सन्ति? 4 षट् 9 5। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। मूर्तद्रव्याणि कति भवन्ति इत्युक्ते अत्र सम्यक् उत्तरं भवति 5 मूर्तद्रव्याणि सन्ति एव। परवर्ती प्रश्नः अस्ति गुणानां संख्या कियती भवति? गुणानां संख्या का अस्ति? 24, 16, 9, 7। पश्यामः चेत् गुणानां संख्या भवति 24। कति गुणाः सन्ति इत्युक्ते 24 गुणाः अत्र सन्ति एव वैशेषिकदर्शने एव। पदार्थाः भवन्ति, पुनश्च एकवारं वदामि, पदार्थाः षड् सन्ति, द्रव्याणि भवन्ति 9, गुणानां संख्या भवति 24। कर्मणः 5, विशेषः अनन्ता, सामान्यं द्विविधं, पुनश्च प्रमाणानि अपि द्विविधं भवति एव। परवर्ती समये अग्रे गच्छामः। सामान्यम् इति पदार्थस्य भेदाः भवन्ति। सामान्य इति कति भेदाः भवन्ति एव। तत्र विकल्पाः भवन्ति एकमेव, द्वौ, त्रयः, चत्वारः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। सामान्यम् इति पदार्थस्य भेदः भवन्ति, द्वौ भेदाः सन्ति एव। परवर्ती प्रश्नः अस्ति शीतस्पर्शवत्वम् इति कस्य लक्षणं? शीतस्पर्शवत्वम् इति कस्य लक्षणं? वायोः, अग्नेः, जलस्य, पृथिव्यः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। शीतस्पर्शत्वम् इति कस्य लक्षणं? वायुः, अग्निः, जलस्य, पृथिव्यः। पश्यामः चेत् अत्र समुचितविकल्पं भवति एव। नाम तृतीयविकल्पः जलस्य एव। शीतस्पर्शवत्वम् इति लक्षणं भवति एव जलस्य। कालोऽपि दिक् इव स्वीक्रियते। कालोऽपि दिक् इव स्वीक्रियते। अनित्यसूक्ष्मश्च नित्य सर्वव्यापी च नवीनः प्राचीनश्च जीवात्मा परमात्मा च। कालोऽपि दिक् इव स्वीक्रियते। अनित्य सूक्ष्मश्च नित्य सर्वव्यापी च नवीनः प्राचीनश्च पुनश्च जीवात्मा परमात्मा च। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। समीचीनविकल्पः भवति एव। कालोऽपि दिक् इव स्वीक्रियते तद्भवति नित्य सर्वव्यापी च इति। परवर्ती प्रश्नः अस्ति प्रशस्तपादाचार्यस्य प्रसिद्धा रचना का? व्योमवती, पदार्थधर्मसंग्रह, दिधिटिका, न्यायकन्दली। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र पश्यामः चेत् पदार्थधर्मसंग्रह इति तस्य रचना भवति। परवर्ती प्रश्नं प्रति गच्छामः। 9. प्रश्नः अस्ति अतीत आदित्यव्यवहारेषु अतीत आदिव्य व्यवहार हेतु इति लक्षण उपेतः को अस्ति? कालः, दिक्, आत्मा, मनः। 4 विकल्पाः सन्ति एव। कालः, दिक्, आत्मा, मनः एवं प्रकारेण 4 विकल्पाः सन्ति एव। पश्यामः चेत् समीचीनविकल्पः भवति कालः इति। परवर्ती प्रश्नं प्रति गच्छामः। वैशेषिकसूत्राणां भाष्य पदार्थधर्मसंग्रह इति के लिखितं? कणादेन, गौतमेन, कपिलेन, प्रशस्तपादेन। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनविकल्पः भवति एव प्रशस्तपादेन इति। वैशेषिकसूत्राणां भाष्यं केन लिखितं? प्रशस्तपादेन लिखितमेव। मित्राणि, एतदेव अद्यतनसत्रमासीत् यत्र वयं चर्चां कृतवन्तः। इत्युक्ते वैशेषिकदर्शनं पुनश्च तस्य परीक्षे उपयोगी केचन प्रश्नानां विषये मिलामः पुनश्च आगामि सत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि।